श्रीमद् भगवद गीता चैप्टर 17 श्लोकास 1 टू 16 अर्जुन उवाच येषा स्त्रपिति मुच्रोज्या यजन्ति श्वेत्थयान्विताः तेषा मृष्ठा तु का कृष्णा सत्त्वमाहो रजस्तमः श्री भगवान उवाच यजन्ति त्रिविधा भवति श्रेष्ठा देहिनां साष्मभावज सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ति सात्विका देवान् यक्षरक्षांसि राजसः प्रेतान् भूतगणांश्चान्ये यजन्ति श्रद्धयान् यजन्ति तामसा जनाः शास्त्रविहितं घोरं तप्यन्ते ये च पूजनाः दम्भाहङ्कारसंयुक्ताः कामरागफलान्विताः कर्षयन्ति शरीरस्थं भूतग्राममजेतसः माञ्जैवान्ति शरीरस्थं तान् विद्यासुरनिश्चयम् आहारस्तुभि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुस्सत्त्वफलारोग्या सुखप्रीतिविवर्धनः रस्या स्निग्धा स्थिरा हृद्या आहारस्सात्विकप्रियाः कत्वं ललवनात्युष्णात् तीक्ष्णरुक्ष्णविदाहिनः आहाराराजुषश्रेष्ठाः दुःखशोकामयप्रदाः यातयामं गतरसं भूतिपर्युषितं च यत् उच्छिष्टमपि जामेतं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य यच्यते निष्ठव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् वीक्ष्यते इच्यते फलतश्रेष्ठः तैयज्ञं विद्धि राजसं विधिहीनमशिष्ठानं मन्त्रहीनवदीक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शरीरं तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनःप्रसादसौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते जीवृदत्ता।